हरिः ॐ। अथ श्रीसूर्याथर्वशीर्षं विनियोगः। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मर्षिः, गायत्री छन्दः, आदित्यो देवता, हंससोऽहमग्निनारायणयुक्तं बीजं, हृल्लेखाशक्तिः, वियदादिसर्गसंयुक्तं कीलकं, चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं, सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं, पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च, सूर्याद्वै खल्विमानि भूतानि जायन्ते, सूर्याद्यज्ञः पर्जन्यो अन्नमात्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षं मृगसि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षमथर्वासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद् वायुर्जायते, आदित्याद् भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्ज्योतिर्जायते, आदित्याद् व्योमदिशो जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति, असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः, आदित्यो वै व्यानः समानोदानोपानः प्राणः, आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः, आदित्यो वै वाक्पाणिपादपायोपस्थाः, आदित्यो वै शब्दस्पर्शरूपरसगन्धाः, आदित्यो वै वचनादानागमनविसर्गानन्दाः, आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे, मृत्योर्मां पाहि भ्राजिष्णवे, विश्वे हेतवे नमः। सूर्याद्भवन्ति भूतानि, सूर्येण पालितानि तु, सूर्ये लयं प्राप्नुवन्ति, यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता, चक्षुर्न उत पर्वतः, चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि, तन्नो सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता नः सुवतु सर्वतातिं, सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे, सूर्य इत्यक्षरद्वयम्, आदित्य इति त्रीण्यक्षराणि, एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति, स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते, अलक्ष्मीर्नश्यति, अभक्ष्यभक्षणात् पूतो भवति, अगम्यागमनात् पूतो भवति, पतितसम्भाषणात् पूतो भवति, असत्सम्भाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत्। सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते, पशून् विन्दति, वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कर्तुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति, स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षिभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्यो अन्नमात्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षं मृगसि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षमथर्वासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद् वायुर्जायते, आदित्याद् भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्ज्योतिर्जायते, आदित्याद् व्योम दिशो जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति, असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानोदानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायूपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे, मृत्योर्मां पाहि भ्राजिष्णवे, विश्वे हेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु, सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः, चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे, सूर्य इत्यक्षरद्वयम्, आदित्य इति त्रीण्यक्षराणि, एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति, स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति। अभक्ष्यभक्षणात् पूतो भवति। अगम्यागमनात् पूतो भवति। पतितसम्भाषणात् पूतो भवति। असत्सम्भाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत्। सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति। वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कर्तुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति, स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षिभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्यो अन्नमात्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि, त्वमेव प्रत्यक्षं ब्रह्मासि, त्वमेव प्रत्यक्षं विष्णुरसि, त्वमेव प्रत्यक्षं रुद्रोऽसि, त्वमेव प्रत्यक्षं मृगसि, त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षमथर्वासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद् वायुर्जायते, आदित्याद् भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्ज्योतिर्जायते, आदित्याद् व्योमदिशो जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति, असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानोदानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायोपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे, मृत्योर्मां पाहि भ्राजिष्णवे, विश्वे हेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु, सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः, चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति। अभक्ष्यभक्षणात् पूतो भवति। अगम्यागमनात् पूतो भवति। पतितसम्भाषणात् पूतो भवति। असत्सम्भाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत् सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति। वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कर्तुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षिभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्यो अन्नमात्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं विष्णुरसि। त्वमेव प्रत्यक्षं रुद्रोऽसि। त्वमेव प्रत्यक्षं मृगसि। त्वमेव प्रत्यक्षं यजुरसि। त्वमेव प्रत्यक्षं सामासि। त्वमेव प्रत्यक्षमथर्वासि। त्वमेव सर्वं छन्दोऽसि। आदित्याद् वायुर्जायते। आदित्याद् भूमिर्जायते। आदित्यादापो जायन्ते। आदित्याज्ज्योतिर्जायते। आदित्याद् व्योमदिशो जायन्ते। आदित्याद्देवा जायन्ते। आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति। असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानोदानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायोपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे मृत्योर्मां पाहि भ्राजिष्णवे विश्वे हेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति अभक्ष्यभक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतितसंभाषणात् पूतो भवति असत्संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत् सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कर्तुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षिभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्यो अन्नमात्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोऽसि। आदित्याद् वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याज्ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति। असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानोदानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायोपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे मृत्योर्मां पाहि भ्राजिष्णवे विश्वे हेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि। एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति। अभक्ष्यभक्षणात् पूतो भवति। अगम्यागमनात् पूतो भवति। पतितसंभाषणात् पूतो भवति। असत्संभाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत् सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कर्तुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षिभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वरथिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः स्वः। सूर्य आत्मा जगतस्तस्थुखश्च सूर्यात् वै खल्विमानि भूतानि जायन्ते। सूर्याद्यज्ञः पर्जन्यो अन्नमात्मा। नमस्त आदित्य त्वमेव केवलं कर्म कर्तासि। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं विष्णुरसि। त्वमेव प्रत्यक्षं रुद्रोऽसि। त्वमेव प्रत्यक्षं मृगसि। त्वमेव प्रत्यक्षं यजुरसि, त्वमेव प्रत्यक्षं सामासि, त्वमेव प्रत्यक्षमथर्वासि, त्वमेव सर्वं छन्दोऽसि। आदित्याद् वायुर्जायते, आदित्याद् भूमिर्जायते, आदित्यादापो जायन्ते, आदित्याज्ज्योतिर्जायते, आदित्याद् व्योमदिशो जायन्ते, आदित्याद्देवा जायन्ते, आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति, असावादित्यो ब्रह्म। आदित्योऽन्तःकरणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वै व्यानः समानोदानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायूपस्थाः। आदित्यो वै शब्दस्पर्शरूपरसगन्धाः। आदित्यो वै वचनादानागमनविसर्गानन्दाः। आनन्दमयो ज्ञानमयो विज्ञानमय आदित्यः। नमो मित्राय भानवे, मृत्योर्मां पाहि भ्राजिष्णवे, विश्वे हेतवे नमः। सूर्याद्भवन्ति भूतानि, सूर्येण पालितानि तु, सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता, चक्षुर्न उत पर्वतः, चक्षुर्धाता दधातु नः। आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नो सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविताधरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रासतां दीर्घमायुः। ओमित्येकाक्षरं ब्रह्म घृणिरिति द्वे अक्षरे, सूर्य इत्यक्षरद्वयम्, आदित्य इति त्रीण्यक्षराणि। एतस्यैव सूर्यस्याष्टाक्षरो मनुः। यः सदा हर हर जपति स वै ब्राह्मणो भवति, स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधिभयात् प्रमुच्यते। अलक्ष्मीर्नश्यति, अभक्ष्यभक्षणात् पूतो भवति, अगम्यागमनात् पूतो भवति, पतितसम्भाषणात् पूतो भवति, असत्सम्भाषणात् पूतो भवति। मध्याह्ने सूर्याभिमुखः पठेत्, सद्योत्पन्नपञ्चमहापातकात् प्रमुच्यते। सैषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते, पशून् विन्दति, वेदार्थान् लभते। त्रिकालमेतज्जप्त्वा कर्तुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति, स महामृत्युं तरति। य एवं वेद इत्युपनिषत्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षिभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवांसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः।